श्री गुरुभ्यो नमः हरिः ओम् यो ब्रह्मा ब्रह्मण उज्जहार प्राणैः शिरः कृत्तिवासाः पिनाकी ईशानो देवः स न आयुद्धधातु तस्मै जुहोमि हविषाग्रतेन बिभ्राजमानः शरीरस्य मध्यात् रोचमानो घर्मरुचिर्य आगात् समृत्युपाशानपनुद्य घोरान्निहायुषेणाघृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भं यमादधात्पुरुरूपं जयन्तम् सुवर्णरम्भग्रहमर्कमर्च्यन्तमायुषे वर्धयामो घृतेन श्रियन्लक्ष्मीमौ बलामम्बिकाङ्गां षष्टीं च यामिन्द्रसेने एत्युदाहुः तां विद्यां ब्रह्मयोनिगुंसरूपामिहायुषे तत्पयामो घृतेन दाक्षायन्यः सर्वयोन्यः स योन्यः सहस्रशो विश्वरूपा विरूपाः ससूनवः सपतयः सयूथ्या आयुषेणोवृतमिदञ्जुषन्ताम् दिव्यागणा बहुरूपा आः पुराणा आयुश्चिदो नः प्रमत्नन्तु वीराने तेभ्यो जुहोमि बहुधा घृतेनामानः प्रजागुम्रीरिशोमोत वीरान् एकः पुरस्ताद्य इदं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगुंसा आं पराये स नो हविर्घृतमिहायुषे एत्तु देवः वसून् रुद्रानादित्यान् मरुतो तसाध्यान् ऋभून् यक्षान् गन्धर्वागश्च पितृगश्च विश्वान् भृगोन् सर्पागश्चाङ्गिरसोऽथ सर्वान् घृतगुं हत्वा स्वायुष्यामः यामशश्वत् विष्णोत्वन्नो अन्तमः शर्म यच्च सहन्त्या प्रतेधारामदुश्च्युत उत्सन्दुकृते अक्षितम् ॐ शान्तः शान्तः शान्तेः हरिः ॐ तत्सते।